अवत्रप्सो अग्मुषुपतिमतिष्ठतु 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 यानः कृष्णो दशभिः सहस्रैः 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 आवर्तमिन्द्रस्यत्याधमन्तम् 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 उपस्नुहितं नृमणामधद्राभिति उपस्नुहितं नृमणामधद्राभिति उपस्नुहितं नृमणामधद्राभिति उपस्नुहितं नृमणामधद्राभिति उपस्नुहितं नृमणामधद्राभिति एतयैवेन्द्रस्थलावृत्यासः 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 असुरान् परिवृष्ट्यति असुरान् परिवृष्ट्यति असुरान् परिवृष्ट्यति असुरान् परिवृष्ट्यति असुरान् परिवृष्ट्यति असुरान् परिवृष्ट्यति पृथिव्यपुंसुमती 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 तामन्वस्थितः संवत्सरो दिवञ्च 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 नैवं विदुषाचार्या अन्ते भासिनौ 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 अन्योन्यस्मै ईदृह्याताम् अन्योन्यस्मै ईदृह्याताम् अन्योन्यस्मै ईदृह्याताम् अन्योन्यस्मै ईदृह्याताम् अन्योन्यस्मै ईदृह्याताम् यो द्रुह्यति यो द्रुह्यति यो द्रुह्यति यो द्रुह्यति यो द्रुह्यति भ्रश्यते स्वर्गाल्लोकात् भ्रश्यते स्वर्गाल्लोकात् भ्रश्यते स्वर्गाल्लोकात् भ्रश्यते स्वर्गाल्लोकात् भ्रश्यते स्वर्गाल्लोकात् इत्युर्दुमण्डलानि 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 सूर्यमण्डलान्याख्यायिकाः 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 अत ऊर्ध्वगुंसनिर्वचनाः अत ऊर्ध्वगुंसनिर्वचनाः अत ऊर्ध्वगुंसनिर्वचनाः अत ऊर्ध्वगुंसनिर्वचनाः अत ऊर्ध्वगुंसनिर्वचनाः